कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। अस्य श्रीकीलकस्तोत्रमहामन्त्रस्य विशुद्धज्ञानऋषिः अनुष्टुप् छन्दः श्रीमहासरस्वतीदेवता ऐं बीजं क्रीं शक्तिः क्लीं कीलकं श्रीचण्डिका प्रसादसिद्ध्यर्थे जपे विनियोगः। अस्य श्रीकीलकस्तोत्रमहामन्त्रस्य विशुद्धज्ञानऋषिः अनुष्टुप् छन्दः श्रीचण्डिका देवता क्लीं बीजं क्लीं शक्तिः क्लूं कीलकं श्रीचण्डिका प्रसादसिद्ध्यर्थे जपे विनियोगः। मार्कण्डेय उवाच विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सोमार्थधारिणे सर्वमेतद्विजानीयान् मन्त्राणामभिकीलकं सोऽभिक्षेममवाप्नोति सततं जाप्य तत्परः सिद्ध्यन्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकम् समक्राण्यभिसिद्ध्यन्ति लोकसङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वै चण्डिकायास्तु तच्च गुह्यं सकारसः समाब्धिर्न च पुण्यस्य तां यतावन्नियन्त्रणां सोऽभिक्षेममवाप्नोति सर्वमेव न संशयः कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः तथादि प्रतिगृह्णाति नान्यदैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं योनिस्कीलाम्बितायैनां नित्यं जपति संस्फुटं ससिद्धसगनशोभि गन्धर्वो जायते नरः न सैवाप्यडदस्य भयं क्वाभिह जायते नाभं मृत्युवचं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारप्य कुर्वीत ह्यकुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नम् इतं प्रारप्यते पुतैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्बधिरुत्सकैः भवत्येव समक्राभि ततः प्रारयप्मे वदतु ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानि परो मोक्षः स्तूयते सा न किं जनैः इति कीलकस्तोत्रं सम्पूर्णम्।